गणानां वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेतसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्रयवतु आनो दिवो बृहतः पर्वदाता सरस्वती यजतागन्तु यज्ञम् हवं देवी दुदुषाना घृताची शक्मान्नो वाचमुशते शृणोतु अग्ने अच्छावदेहनः प्रतिनः सुमना भव रणो यच्छ बृहस्पते धनदा असिनस्त्वम् रणो यच्छत्पर्यमा प्रभगः प्रबृहस्पतिः प्रदेवा प्रोतसूनृता प्रवाग्देवी ददातु नः विमिमे त्वा पयस्वतीम् देवानां धेनुगुं सुदुघामनपस्फुरन्तीम् इन्द्रः सोमं पिबतु क्षेमो अस्तु नः साङ्ग्रहण्येष्ट्या गजते इमां जनतां संगृह्णानीति द्वादशारत्नीरशना भवति द्वादश मासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यै श्रियमेवावरुन्धे शीते वाते पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे बहुवैवः पश्वादैवः पजामिकायै बहुव्रीहियवायै बहुमाशतिलायै बहुहिरण्यायै बहुहस्तिकायै बहुदासपुरुषायै रयिपत्यै पुष्टिपत्न्यै बहुरागस्पोषायै राजास्तु शतं जीव शरदो वर्धमान इत्यभिनमको भवति शतमिति शतं दीर्घमायुर्मरुत एनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुर्ता अग्ने हविषो दुशानो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमम् स्वातिष्केशो घृतनिर्निक्पावकः सुयज्ञो अग्निर्यतथागदेवान् घृतप्रतीको घृतयो निरग्निः घृतैः समिद्धो घृतमस्यान्नम् घृतपृषस्त्वा सरितो वहन्ति घृतं पिबन् सुयजा यक्षि देवान् आयुर्दा अग्ने हविषो दुशानः घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमम् पश्यति पुत्रं पश्यति पौत्रं प्रप्रजया पशुभिर्मिथुनैर्जायते यस्यैवं विदुषोऽग्निहोत्रं जुह्वति य उचैन देवं वेद शतमानं भवति शतायुः पुरुषस्य तेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति। महाकाली महालक्ष्मी महासरस्वती स्वरूप व्याघ्रवाहिनी श्री विजयदुर्गा देवतार्पितमस्तु। गुरुकटाक्ष सिद्धिरस्तु। गुरु अनुग्रह प्रसादेन नूतन संवत्सर विकारी नाम संवत्सर आयुरारोग्य अष्टैश्वर्याभिवृद्धिरस्तु। सत्या एता आशिषः सन्तु। गोत्राभिवृद्धिरस्तु। वंशाभिवृद्धिरस्तु। अधिदेवता प्रत्यधिदेवता सहित आदित्यादि नवग्रह। अनुग्रह प्रसाद सिद्धिरस्तु। अपमृत्यु परिहार द्वारा आयुष्याभिवर्धनमस्तु।